ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. కీలకం అస్య శ్రీకీలక స్తోత్రమంత్రస్య అస్య శ్రీకీలకస్తోత్రమంత్రస్య అస్య శ్రీకీలకస్తోత్రమంత్రస్య అస్య శ్రీకీలకస్తోత్రమంత్రస్య శివ ఋషిః శివ ఋషిః శివ ఋషిః శివ ఋషిః అనుష్టుప్ ఛందః అనుష్టుప్ ఛందః అనుష్టుప్ ఛందః అనుష్టుప్ ఛందః శ్రీ మహాసరస్వతీ దేవత श्री महासरस्वती देवता श्री महासरस्वती देवता श्री महासरस्वती देवता శ్రీ జగదంబా ప్రీత్యర్థం సప్తశతీ పాఠాంగ జపే వినియోగః श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः ఓం నమశ్చండికాయై ॐ नमश्चण्डिकायै ॐ नमश्चण्डिकायै ॐ नमश्चण्डिकायै ఓం మార్కండేయ ఉవాచ ॐ मार्कण्डेय उवाच ॐ मार्कण्डेय उवाच ॐ मार्कण्डेय उवाच విశుద్ధజ్ఞానదేహాయ विशुद्धज्ञानदेहाय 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 త్రివేదీ దివ్యచక్షుషే त्रिवेदी दिव्यचक्षुषे त्रिवेदी दिव्यचक्षुषे त्रिवेदी दिव्यचक्षुषे శ్రేయః ప్రాప్తినిమిత్తాయ श्रेयः प्राप्तिनिमित्ताय श्रेयः प्राप्तिनिमित्ताय श्रेयः प्राप्तिनिमित्ताय నమః సోమార్ధదారిణే नमः सोमार्धधारिणे नमः सोमार्धधारिणे नमः सोमार्धधारिणे సర్వమేతద్వినాయస్తు सर्वमेतद्विनायस्तु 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 మంత్రాణామపి కీలకం मन्त्राणामपि कीलकम् मन्त्राणामपि कीलकम् मन्त्राणामपि कीलकम् సోపి క్షేమమవాప్నోతి सोऽपि क्षेममवाप्नोति सोऽपि क्षेममवाप्नोति सोऽपि क्षेममवाप्नोति సతతం జాప్య తత్పరః सततं जाप्य तत्परः सततं जाप्य तत्परः सततं जाप्य तत्परः సిద్ధ్యంత్యుచ్చాటనాదీని सिद्ध्यन्त्युच्चाटनादीनि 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 వస్తూని సకలాన్యపి वस्तूनिः सकलान्यपि वस्तूनिः सकलान्यपि वस्तूनिः सकलान्यपि ఏతేన స్తువతాం నిత్యం एतेन स्तुवतां नित्यम् एतेन स्तुवतां नित्यम् एतेन स्तुवतां नित्यम् స్తోత్రమాత్రేణ సిద్ధ్యతి स्तोत्रमात्रेण सिद्ध्यति स्तोत्रमात्रेण सिद्ध्यति स्तोत्रमात्रेण सिद्ध्यति న మంత్రో నౌషధం తత్ర
न मन्त्रो नौषधं तत्र न मन्त्रो नौषधं तत्र न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते न किञ्चिदपि विद्यते न किञ्चिदपि विद्यते न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत विना जाप्येन सिद्ध्येत विना जाप्येन सिद्ध्येत विना जाप्येन सिद्ध्येत सर्वमुच्चाटनाधिकम् सर्वमुच्चाटनादिकम् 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 समग्राण्यपि सिद्ध्यन्ति समग्राण्यपि सिद्ध्यन्ति समग्राण्यपि सिद्ध्यन्ति समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः लोकशङ्कामिमां हरः लोकशङ्कामिमां हरः लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास कृत्वा निमन्त्रयामास कृत्वा निमन्त्रयामास कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् सर्वमेवमिदं शुभम् सर्वमेवमिदं शुभम् सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु स्तोत्रं वै चण्डिकायास्तु स्तोत्रं वै चण्डिकायास्तु स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसः तच्च गुह्यं चकारसः तच्च गुह्यं चकारसः तच्च गुह्यं चकारसः समाप्तिर्न च पुण्यस्य समाप्तिर्न च पुण्यस्य समाप्तिर्न च पुण्यस्य समाप्तिर्न च पुण्यस्य तां यथा वन्नियन्त्रणाम् तां यथा वन्नियन्त्रणाम् तां यथा वन्नियन्त्रणाम् तां यथा वन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सोऽपि क्षेममवाप्नोति सोऽपि क्षेममवाप्नोति सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः सर्वमेव न संशयः सर्वमेव न संशयः सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् कृष्णायां वा चतुर्दश्याम् कृष्णायां वा चतुर्दश्याम् कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः अष्टम्यां वा समाहितः अष्टम्यां वा समाहितः अष्टम्यां वा समाहितः दधाति प्रतिगृह्णाति ददाति प्रतिगृह्णाति ददाति प्रतिगृह्णाति ददाति प्रतिगृह्णाति இந்த இடத்துல பிடிச்சு சொல்லலாம் ததாத் ओके प्रतिगृह्णाति ददाति प्रतिगृह्णाति ददाति प्रतिगृह्णाति ददाति
प्रतिगृह्णाति नान्यथैषा प्रसीदति नान्यथैषा प्रसीदति नान्यथैषा प्रसीदति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन इत्थं रूपेण कीलेन इत्थं रूपेण कीलेन इत्थं रूपेण कीलेन महादेवेन कीलितम् महादेवेन कीलितम् महादेवेन कीलितम् महादेवेन कीलितम् यो निष्कीलां विधायैनाम् यो निष्कीलां विधायैना यो निष्कीलां विधायैना यो निष्कीलां विधायैना नित्यं जपति संस्फुटम् नित्यं जपति संस्फुटम् नित्यं जपति संस्फुटम् नित्यं जपति संस्फुटम् ससिद्धः सगणः सोऽपि ससिद्धस्तगणस्तोऽपि ससिद्धस्तगणस्तोऽपि ससिद्धस्सगणस्तोऽपि गन्धर्वो जायते वने गन्धर्वो जायते वने गन्धर्वो जायते वने गन्धर्वो जायते वने न चैवाप्यटतस्तस्य न चैवाप्यटतस्तस्य न चैवाप्यटतस्तस्य न चैवाप्यटतस्तस्य भयं क्वापि हि जायते भयं क्वापि हि जायते भयं क्वापि हि जायते भयं क्वापि हि जायते नापमृत्युवशं याति नापमृत्युवशं याति नापमृत्युवशं याति नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् मृतो मोक्षमवाप्नुयात् मृतो मोक्षमवाप्नुयात् मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ज्ञात्वा प्रारभ्य कुर्वीत ज्ञात्वा प्रारभ्य कुर्वीत ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ह्यकुर्वाणो विनश्यति ह्यकुर्वाणो विनश्यति ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् ततो ज्ञात्वैव सम्पन्नम् ततो ज्ञात्वैव सम्पन्नम् ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः इदं प्रारभ्यते बुधैः इदं प्रारभ्यते बुधैः इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् सौभाग्यादि च यत्किञ्चित् सौभाग्यादि च यत्किञ्चित् सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने दृश्यते ललनाजने दृश्यते ललनाजने
दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तत्सर्वं तत्प्रसादेन तत्सर्वं तत्प्रसादेन तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् तेन जाप्यमिदं शुभम् तेन जाप्यमिदं शुभम् तेन जाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् शनैस्तु जप्यमानेऽस्मिन् शनैस्तु जप्यमानेऽस्मिन् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः स्तोत्रे सम्पत्तिरुच्चकैः स्तोत्रे सम्पत्तिरुच्चकैः स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि भवत्येव समग्रापि भवत्येव समग्रापि भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ततः प्रारभ्यमेव तत् ततः प्रारभ्यमेव तत् ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन ऐश्वर्यं यत्प्रसादेन ऐश्वर्यं यत्प्रसादेन ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः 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 शत्रुहानिः परो मोक्षस् शत्रुहानिः परो मोक्षः शत्रुहानिः परो मोक्षः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः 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 ॐ श्रीजगदम्बार्पणमस्तु ॐ श्रीजगदम्बार्पणमस्तु ॐ श्रीजगदम्बार्पणमस्तु ॐ श्रीजगदम्बार्पणमस्तु